वरुणं भगराधनं कामद्या देहायं कानेन्द्रेभ्यों कामावागनिस्तावන सन्निधानिपदनवन्दनमगा वर्णदेवताभ्यो स्वाहा अर्घ्यं समर्पयामि मगावतं धन्यं गायकसिनीअम्बिका रामंगा गसिनीअम्बिका देवी मूर्तये नमो नमः विद्या देहानं कानेन्द्रेभ्यो आवागनसम्पूर्ति अर्घ्यं दत्वा मगा गसिनीअम्बा समेतं वर्णदेवताभ्यो स्वाहा नामेदं परिमलवन्दनं पुष्पाणि मम मगा पंचगव्यवो यामारामयेन तव तदगस्तण्डिलेन वदं विदाय तत्पयं स्वयं दिवं श्रीमहां ईशान सर्वविद्यानां ईश्वरसर्वभूतानां ब्रह्मणाधिपते ब्रह्मणोऽधिपते ब्रह्मा शिवं यदाशिवं गों ईशानाय नमो नमः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् नमो नमः ओं गीं सत्पुरुषां कालपुरुषां मघोरेभ्यो तन्मोरेभ्यो घोरघोरेभ्यो सर्वेभ्यो नमस्ते अस्त्ररूपेभ्यो नमो नमः घोराय नमो नमः वामदेवाय नमो ज्येष्ठाय नमो श्रेष्ठाय नमो रुद्राय नमः कालाय नमो गणविकर्णाय नमो अमलाय नमो बलविकर्णाय नमो बलब्रह्ममदनाय सर्वभूतमनोन्मनाय नमो किं वामदेवाय नमो नमः सत्यो जातं प्रवर्तयामि सत्यो जाताय वै नमो नमः भवे भवेनादि भवे भस्मानां भवद्भवाय नमो नमः किं सत्यो जातां सत्यो जाताय नमो नमः मध्यं शिवाय नमो नमः तन्मगेताय विद्महे वक्रतुण्डाय धीमहि तन्नो शिवः प्रचोदयात् नमो नमः विद्यादिगणेभ्यो नमः वानसम्पूर्त्यं अर्घ्यं दत्त्वा शिवाय नमो नमः संभ्रम्य नमः मगरवागनाय भगेदिलादिवाय धीमहि तन्नो वर्णः प्रचोदयात् शिवाय स्वाहा मङ्गलम् प्रचोदयात्